शिवं नरोदमकल्याणमरोदः जनं सन्मदां शस्त्रवृत्तिविनाशाय दिव्यज्योतिर्नमोऽस्तु ते राज्यं प्रेणवितापयं गृहणामः भक्तादेवमार्गं दिव्यज्योतिर्नमोऽस्तु वाचमजनयन्त देवास्तां विश्वरूपाः पशवो वदन्ते स्थानन्देश्वमुर्जं दुहान्तरोक्षा कन्ये च मने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्निधिं कुरु पूजा बृहस्पतये नमः ओम शुक्राय नमः ओम गन्धारगन्धवत्तमः आग्रहे सर्वदेवानां धूपो ఆ పండ్ల మీద టెంకాయలు పరోక్షయాన్ని దే యోనా ప్రచోదయ నారికేల పరోదకేన వేదయామి సత్యమృతం ప్రసించామి అమృతమసర్వమసు ఓం వేదాహమేక పురుషం మహంతమాదిత్యవర్ణం తమసత్సవారే ఓం असजमानस्य ध्यायामि आद्यं समर्पयामि हस्तयोः आद्यं समर्पयामि हस्तयोः आद्यं समर्पयामि मुखाम्बुजेन शुद्धः सहस्रपादो सभूमिं विश्वतो रुद्रः अत्यधिष्ठितशाङ्गलो पुरुष एवेदकं सर्वमिद्भूतमच्छमव्योदा तमेव विज्ञानं प्रतिभवतेकमस्तु ॐ नदिग्रावण्यकारशं विष्णोरस्वस्यवाजिनः शिरभेणामकारकर्तकमायुषिताशतभूतकृष्णापयामि रमा सत्यनारायण स्वामी नमः तज्ञाविष्टेकमस्तु ओम शंभो विश्वनारायण देवक्षं परमपदं मयं विश्वामित सत्कर्मदसं विनोदान्यावः प्राणावावः आवासं प्राणाव शापलैकनक मेल्वर्ति संप्रोक्षया अतः प्राणप्रतिष्ठापनमहामन्त्रस्य अघोर ऋषिः अनुष्ठच्छन्दः सङ्कर्षमूर्तिस्वरूप ईशोवादित्यः ओम हं ह्रीर्मूर्ति श्रीरमसत्यनारायण स्वामी देवता प्राणाः इह प्रभावः जातवेदो लक्ष्मीगणामिनि वस्यं देवहितमिदायोः वस्तेन्द्रस्यवास्तेष्व अद्विति तपरवटित आ तुलसा पे इच्छेष्यामः अतः तुलसी दामोदर Sweet